निर्देशक महोदयाय प्रणामः। सर्वेषां स्वागतम्। अद्य वयम् एतान् विषयान् पश्यामः मानमयोदय अनुसारेण। ते च विषयाः कति विधः हेतुः भवति इति एकः विषयः। तत्र केवल व्यतिरेकी हेतुः अस्ति न वा इति विचारः। तृतीयः विषयः कति अवयवाः इति। प्रथमतः व्याप्तिः यत्र वर्तते तत् व्याप्यम् इत्युच्यते खलु। तत् व्याप्यं कतिविधम् इति पश्यामः। बौद्धाः तादात्म्य तदुत्पत्तिभ्यामेव व्याप्तिसिद्धिः इत्याहुः। यथा शिंशपात्वस्य वृक्षत्वेन व्याप्तौ तादात्म्यं धूमस्य अग्निना व्याप्तौ तदुत्पत्तिः इति। बौद्धानाम् इदं मतं वर्तते। कार्यकारणभावाद्वा स्वभावाद्वा नियामकात् अविनाभाव नियमः दर्शनात् न दर्शनात् इति। अस्य श्लोकस्य अर्थः कः इति चेत् यत्र कार्यकारणभावः वर्तते तत्र अविनाभावः गृह्यते। अविनाभावो नाम व्याप्तिः। उदाहरणं वह्निमान् धूमात् इति। वह्नेः धूमस्य च कार्यकारणभावः वर्तते किल। एवं स्वभावाद्वा नियामकात् इत्युक्तम्। स्वभावो नाम तादात्म्यं। तादात्म्येन व्याप्तिः गृह्यते। तत्र उदाहरणम् अयं वृक्षः शिंशपायाः इति। शिंशपा इति कस्यचित् वृक्षविशेषस्य नाम। तत्र शिंशपा इति हेतुः। तेन हेतुना वृक्षत्वं साध्यते। वृक्षविशेषः एव शिंशपा इति कृत्वा तादात्म्यं वर्तते इति। तादात्म्य तदुत्पत्तिभ्यां व्याप्तिसिद्धिः इति तेषां मतं। तत् न स्वीक्रियते। पश्यतु, कृत्तिकोदयेन रोहिण्यासक्तिः अनुमीयते। तत्र तादात्म्यमपि नास्ति, कार्यकारणभावोऽपि नास्ति। अयम् आकाशभागः रोहिणी नक्षत्र सन्निधानवान् कृत्तिका नक्षत्र उदयवत्वात् इति अनुमानं क्रियते। कृत्तिका नक्षत्र अनन्तरं रोहिणी नक्षत्रं भवति। तत्र तादात्म्यमपि नास्ति, कार्यकारणभावमपि नास्ति। अस्माभिः अन्यदपि उदाहरणं वक्तुं शक्यते। सत्तावां द्रव्यत्वात् इति उदाहरणं। यत्र द्रव्यत्वम् अस्ति तत्र सत्ता इति जातिः अस्ति। तयोः कार्यकारणभावः नास्ति, तादात्म्यमपि नास्ति। अत्र ग्रन्थे
कश्चन श्लोकः पठितः। अयं श्लोकः मुख्यः। व्याप्तिः नियमः प्रतिबन्धः अव्यभिचारस्तथा अविनाभावः व्याप्यं पुनः नियम्यं गमकं लिंगं च साधनं हेतुः इति उभयोः पर्यायाः इति तस्य तु दर्शनं त्रिविधम् इति अस्ति। तत्र प्राचीनग्रन्थेषु प्रतिबन्धः इति शब्दः व्याप्तिपर्यायतया प्रयुक्तः। नवीनग्रन्थेषु प्रतिबन्धो नाम विरोधः इत्युक्तम्। प्राचीनग्रन्थेषु प्रतिबन्धः इति शब्दः व्याप्तिपर्यायतया प्रयुक्तः इति वयं जानीमः। अत्र ग्रन्थकारः तं विषयं लिखति। पश्यन्तु, व्याप्तिः, नियमः, प्रतिबन्धः, अव्यभिचारः, अविनाभावः, एते शब्दाः पर्यायाः। व्याप्यं, नियम्यं, गमकं, लिंगं, साधनम् इति शब्दाः हेतुपर्यायाः शब्दाः। वैशेषिक दर्शने इदं सूत्रं पठितम्। हेतुरपदेशो लिंगं कारणमिति अनर्थान्तरम् इति। तत्र नैयायिकग्रन्थेषु परामर्शस्य तृतीयलिङ्गपरामर्शः इति नाम। तृतीयलिङ्गपरामर्शः इति नाम कथमस्ति इति प्रश्ने अत्र ग्रन्थकारः वदति मानमेयोदये। व्याप्तिग्रहणवेलायाम् एकवारं धूमो दृष्टः, पर्वते एकवारं धूमो दृष्टः, पुनः व्याप्तिस्मरणानन्तरं तादृशो धूमः अत्र अस्ति इति यद् अनुसन्धानं तत्र तृतीयवारं धूमस्य ग्रहणं भवति इति एते लिखन्ति। एते च नैयायिकवत् विशिष्टपरामर्शं न स्वीकुर्वन्ति। तथापि तृतीयवारं धूमस्य ज्ञानम् अनुसन्धानरूपम् अस्ति, तादृशः धूमः अत्र अस्ति इत्याकारकम् इति मन्वते। तत्र शबरस्वामिना अनुमानम् एकदेशदर्शनात् एकदेशान्तरे असन्निकृष्टे अर्थे बुद्धिः इत्युक्तम्। असन्निकृष्टे अर्थे बुद्धिः इत्यनेन किमत्र विवक्षितम् इति चेत् मया इदं पूर्वमेव उक्तं पद्यम् असन्निकृष्टवाचा च द्वयमत्र जिहासितं ताद्रूप्येण परिच्छित्तिः तद्विपर्ययतोऽपि वा इति। असन्निकृष्टपदेन अगृहीतग्राहित्वं विवक्षितम्, अबाधितार्थ विषयकत्वं विवक्षितम् इति अस्य श्लोकस्य अर्थः। ताद्रूप्येण परिच्छित्तिः नाम येन आकारेण अत्र अस्माभिः गृह्यते तेन आकारेण पूर्वमेव ग्रहणं न स्यात् इत्यर्थः। तद्विपर्ययतोऽपि वा इति अस्ति। तत्र बाधितार्थकत्वाभावः उक्तः। एवञ्च बाधितार्थकत्वं गृहीतग्राहित्वं च जिहासितम् इति श्लोकस्य अर्थः। अयं कुमारिलभट्टपादानां श्लोकः। अत्र अनुमानविषये चार्वाकाणां कश्चन प्रश्नः वर्तते।
पर्वतः वह्निमान् धूमादित्यत्र अग्निविशेषः अनुमेयो वा अग्निसामान्यम् अनुमेयं वा इति प्रश्नः। तत्र प्रभाकर तत्र चार्वाकः पृच्छन्ति अग्निविशेषः नाम पर्वतीय अग्निः। पर्वतीय अग्निना साकं व्याप्तिः कुत्र गृहीता? पर्वतीय अग्निः पर्वतीय अग्नित्वेन रूपेण पूर्वं न गृहीतः एव, तेन समं व्याप्तिग्रहणं नास्त्येव। अतः पर्वतीय अग्निः पूर्वं न गृहीतः इत्यतः तेन समं व्याप्तिग्रहणं वक्तुं न शक्यते। वास्तु वह्निसामान्यम् अनुमेयम् इति ब्रूमः इति चेत् तत्र वदति वह्निसामान्यम् अनुमेयम् इति वक्तुं न शक्यते। कुतः? वह्निसामान्यं तु ज्ञातमेव। सामान्यतः वह्निः अस्माभिः न ज्ञातो वा? वह्निरस्ति इति ज्ञातमेव इति चेत् कश्चन श्लोकः तदुक्तः वर्तते। विशेषे अनुगमाभावः सामान्ये सिद्धसाधनम् अनुमाभङ्गपङ्केऽस्मिन् निमग्नाः वादिदन्तिनः इति। विशेषे अनुगमाभावः व्याप्तिग्रहणाभावः सामान्ये सिद्धसाधनम् अग्निसामान्यं यदि साध्यते तर्हि सिद्धसाधन दोषः भवति इति तस्य श्लोकस्य अर्थः। अनुमा भंग पंके अस्मिन् वादिदन्तिनः निमग्नाः इति परिहासं करोति चार्वाकः। चार्वाकमते प्रत्यक्षम् एकम् एव प्रमाणम् इति। अत्र सिद्धान्तः अस्माभिः वह्निसामान्यं साध्यते इति नोच्यते, वह्निविशेषः साध्यते इत्यपि नोच्यते। किम् अस्माभिरुच्यते इति चेत् अत्र पंक्तिः अस्ति, इह च यद्यपि अनियत विशेष आलिंगितम् अग्निसामान्यं व्याप्ति वेलायामेव गृहीतं तदेव च अनुमेयं तथापि इदानीं पर्वते वह्निरस्ति इति देशकाल विशेषस्यापि अनुमीयमानत्वात् तस्य च पूर्वम् अप्राप्तत्वात् सिद्धसाध्यत्वस्य अनवकाश एव इति। इदानीं पर्वते वह्निरस्ति इति अनुमीयते। सामान्यतः वह्निः अस्माभिः पर्वतोऽपि ज्ञातः। एवं देशविशेषोऽपि पर्वतः इति पूर्वं ज्ञात एव। तथापि पर्वते अस्मिन् काले वह्निरस्ति इति अनुमितिः स्वीक्रियते चेत् तत्र पूर्वम् अगृहीतः काल देश विशेष संबंधः अनुमेयः इत्युच्यते। एतस्मिन् विषये पार्थसारथि मिश्रैः उक्तम् अहम् अत्र स्मारयामि। सुलभतया इदं वक्तव्यम्। पर्वतः पूर्वं ज्ञातो वा न वा? ज्ञातः। वह्निः पूर्वं ज्ञातो वा न वा? ज्ञातः। महारसादो वह्निः ज्ञातः एव। तर्हि अस्मिन् अनुमिति विशेषे अनुमिति रूपे ज्ञाने किं नाम पूर्वम् अगृहीतम् अस्ति इति प्रश्नः।
पार्थसारथि मिश्राः वदन्ति पर्वतस्य अग्नेश्च यः सम्बन्धः स सम्बन्धः पूर्वम् अज्ञातः एवञ्च अगृहीतग्राहित्वम् अत्र भवति। शबरस्वामिना यत् असन्निकृष्टपदं प्रयुक्तं तत् असन्निकृष्टपदं सार्थकमेव, यतः अनिमितेः अगृहीतग्राहित्वं वर्तते इति। अत्र ग्रन्थे श्लोकरूपेण पार्थसारथि मिश्रमतम् उक्तमस्ति। धूमस्य शैलनिष्ठत्वरूपाया पक्षधर्मतातया पर्वतसम्बन्धः वह्नेः अपि अवगम्यते इति अयं श्लोकः। धूमस्य शैलनिष्ठत्वरूपाया पक्षधर्मता, धूमः पर्वते वर्तते इति तु अस्माभिः ज्ञायते, तस्य ज्ञानस्य पक्षधर्मता ज्ञानमिति नाम। तया पक्षधर्मतया वह्नेः पक्षसम्बन्धो ज्ञायते। अयं सम्बन्धः नूतनः। अन्योपि विशेषः पार्थसारथि मिश्रैः उक्तः, सः अस्मिन् ग्रन्थे नोक्तः, तथापि अहं वदामि भाट्टमीमांसकानां तत् मतं वर्तते। यत्र यत्र धूमः तत्र वह्निः इति व्याप्तिः इति ब्रुवाणाः भवन्ति तार्किकाः। भाट्टास्तु एवं वदन्ति, तथा नास्ति। सर्वे धूमवन्तः वह्निमन्तः इति तु अनुमानं विना न ज्ञायते। तदपि ज्ञानम् अनिमितिरेव इति पार्थसारथि मिश्राणां मतम्। एवञ्च अनिमितिद्वयं वर्तते। सर्वे धूमवन्तः वह्निमन्तः इति एका अनिमितिः, पर्वतो वह्निमान् इत्यपि अनिमितिरेव। व्याप्तिज्ञानं कीदृशम् एतेषां मते इति चेत्, व्यभिचारज्ञानं नास्ति, परिदृश्यमानेषु धूमवत्सु वह्निमत्वस्य ग्रहणम् इत्येतावदेव। न हि सर्वेषु धूमवत्सु वह्निमत्वं ग्रहीतुम् अस्माभिः प्रत्यक्षेण शक्यते। तादृशं ज्ञानं तु अनिमितिरेव इति पार्थसारथि मिश्राणाम् आशयः। अयं नूतनः प्रकारः भाट्टमते वर्तते इति अस्माभिः ज्ञातव्यम्। गुरुमते कश्चन विशेषः वर्तते। गुरुमते अनुभूतिः प्रमा इति स्वीकृतम्। गुरुमते गृहीतग्राहित्वं प्रमात्वस्य बाधकं न भवति। गुरुमते हि अनुभूतिः प्रमा इति स्वीक्रियते। ते हि वदन्ति व्याप्तिग्रहण काले एव पर्वते वह्निः अवगतः, तर्हि पर्वतो वह्निमान् इति ज्ञानं गृहीतग्राही भवति, गृहीतमेव विषयीकरोति इति पृष्ट्वा सत्यं गृहीतग्राहित्वम् अस्माभिः स्वीक्रियते इत्युक्तम्। तदेव अस्मिन् ग्रन्थे अनुदितं। गुरुस्तु आह धूमवतो देशस्य वह्निमत्वमपि अस्ति इति व्याप्तिवेलायामेव, व्याप्तिवेलायां नाम व्याप्तिग्रहणवेलायामेव
गृहीतत्वात् धूमवत्वमेव पर्वतस्य इदानीम् अपूर्वं गृहीतव्यम्। पर्वतस्य धूमवत्वमेव अपूर्वं गृहीतव्यम्। अग्निमत्वं तु तस्य पूर्वं गृहीतमेव अवगम्यते इति। पर्वते धूमवत्वम् इदानीम् अस्माभिः अवगम्यते, अग्निमत्वं तु पूर्वमेव ज्ञातम् इति ते वदन्ति। आहुश्च प्रकरणपञ्चिकाकाराः शालिकनाथाः नन्वेवं संबंध नियम अवसाय समये एव यावत् धूमादि भावितया अग्न्यादि संबंधस्य अवगमात् धूमादि सत्ता निश्चयात् अधिकं निश्चेतव्यं नावशिष्यते इति अनुमानं न प्रमाणं स्यात्। सत्यं स्यादेतत् यदि अनधिगतार्थगन्तृत्वं भवेत् प्रमाणलक्षणम्। प्रकरणपञ्चिका इति ग्रन्थः शालिकनाथ निर्मितः अत्यन्तं प्रामाणिकः गुरुमतग्रन्थः। अस्य वाक्यस्य अर्थः स्पष्टः एव। अयमेव अर्थः एतैः पंक्त्यन्तरेण अनूदितः। सम्बन्धग्रहणसमये एव व्याप्तिग्रहणसमये एव वह्निमत्वं पर्वते अवगतम्। पर्वते इदानीं किम् अवगम्यते? पर्वतो धूमवान् इति एकः अंशः अवगम्यते। तदपेक्षया अधिकं किमपि नास्ति इति तेषाम् आशयः। तर्हि तेषां मते अनुमितिः इति एका प्रमा अस्ति वा न वा इति चेत् अस्ति। वयं तु गृहीतग्राहित्वम् अनुमिते स्वीकुर्मः, तथापि प्रमात्वं स्वीकुर्मः। किं नाम प्रमालक्षणम्? अनुभूतित्वम्। पर्वतः वह्निमान् इति यत् ज्ञानं तत् ज्ञानम् अनुभवः एव। तदुपरि विचारः कृतः तत्र। कथं पूर्वं पर्वते वह्निमत्वं ज्ञातं चेत् इदानीं जायमान धीः गृहीतग्राहिणी इति भवता स्वीक्रियते। स्मृतिर्भवतु सा इति चेत् सा स्मृतिः न भवति। स्मृतिः संस्कारजन्या धी भवति। अत्र तु संस्कारजन्यत्वं नास्ति। एतादृश व्याप्तिग्रहण समनन्तरं जायमानत्वात् इत्येवं रीत्या ते उपादानं कुर्वन्ति। तन्मतं एते न स्वीकुर्वन्ति। वह्निमत्वं पूर्वं ज्ञातं धूमवत्वं तु न ज्ञातम् इति कथनं तत्र गुरोः अयम् उन्मादः इति लिखन्तीयते। धूमवत्वं तु न ज्ञातं वह्निमत्वं ज्ञातम् इति कथं वक्तुं शक्यते इति एतेषाम् आशयः। इदम् अनुमानं त्रिविधं भवति इति नैयायिकाः ब्रुवन्ति। अन्वय व्यतिरेकी, केवलान्वयी, केवल व्यतिरेकी इति। तत्र तर्कसंग्रहादि ग्रन्थेषु इदं प्रसिद्धं वर्तते। अन्वय व्याप्तिर्नाम हेतोः साध्येन सह सहचार ग्रहणात् ज्ञायमाना व्याप्तिः अन्वय व्याप्तिः। व्यतिरेक व्याप्तिर्नाम साध्याभावस्य हेत्वभावेन सह सहचार ग्रहणात् अवगम्यमाना व्याप्तिः। कुत्रचित् अन्वय व्याप्तिरपि भवति, व्यतिरेक व्याप्तिः अपि भवति। यथा वह्निमान् धूमात् इत्यत्र
यत्र यत्र धूमः तत्र वह्निः, यत्र यत्र वह्निर्नास्ति तत्र धूमो नास्ति इति उभयविध व्याप्तिरपि वर्तते इति स्थितिः। अत्र एकं सूक्ष्मं प्रमेयं ज्ञातव्यं वर्तते। यत्र यत्र धूमः तत्र तत्र वह्निः इति न वक्तव्यम्। यत्र यत्रेति वीप्सायाः प्रयोगे सति वीप्सा नाम द्विरुक्तिः, वीप्सा नाम द्विरुक्तिः। यत्र यत्रेति वीप्सायाः प्रयोगः यदि क्रियते तदनन्तरं तत्र तत्रेति वीप्सा न कर्तव्या इति तत्त्वचिन्तामणिकारस्य अभिप्रायः। परन्तु अस्य अपवादः अपि वर्तते। ससभूमिपालः इति महाकविना प्रयुक्तं वर्तते। मालती माधवम् इति काव्ये तत्र एकवारमेव तच्छब्दः प्रयुक्तः वर्तते इत्यपि तेन प्रदर्शितं वर्तते। अयम् अन्यः विषयः। परन्तु नियमः एवं वर्तते, तत्र तत्रेति न प्रयोक्तव्यम्। एकवारं तत्रेति प्रयोगेणैव यत्र यत्रेति वीप्सया उपात्तं व्यापकत्वं लभ्यते इति आशयः। अत्र केवल व्यतिरेकी इति एकम् अस्ति। केवलान्वयी इत्यपि अस्ति। यत्र अन्वय व्याप्तिरेव अस्ति, व्यतिरेक व्याप्तिर्नास्ति, तत् हेतुः केवलान्वयी हेतुः। उदाहरणं ज्ञानं ज्ञानांतर प्रकाश्यं वस्तुत्वात् घटवत् इति। ज्ञानं ज्ञानांतर प्रकाश्यं ज्ञानांतरस्य विषयः वस्तुत्वात् घटवत् इति अनुमानं। तत्र व्यतिरेक व्याप्तिर्नास्ति। यत्र ज्ञानांतर प्रकाश्यत्वं नास्ति तत्र वस्तुत्वं नास्ति इति वक्तुं न शक्यते। ज्ञानांतर प्रकाश्यत्वं यत्र नास्ति तत्र वस्तुत्वं नास्ति इति वक्तुं न शक्यते। कुतः? ज्ञान प्रकाश्यत्वाभावः अप्रसिद्धः, वस्तुत्वाभावोऽपि अप्रसिद्धः। अत्र ज्ञानांतर प्रकाश्यत्वम् इत्यस्य स्वव्यतिरिक्त ज्ञान प्रकाश्यत्वम् इत्यर्थः। स्वव्यतिरिक्त ज्ञान प्रकाश्यत्व अभावः अप्रसिद्धः। लोके सर्वेपि पदार्थाः स्वव्यतिरिक्त ज्ञान प्रकाश्याः एव इति। केवल व्यतिरेकी इति एकमस्ति। सर्वं ज्ञानं स्वप्रकाशं ज्ञानत्वात् इति उच्यते चेत् केवल व्यतिरेकी भवति। अत्र पश्यतु, यत्र यत्र ज्ञानत्वं तत्र तत्र स्वप्रकाशत्वं यथा इति अन्वय दृष्टान्तः नास्ति। एवं वक्तुं शक्यते, यस्य स्वप्रकाशत्वं नास्ति तस्य ज्ञानत्वमपि नास्ति इति वक्तुं शक्यते। घटः स्वप्रकाशो न, स च ज्ञानत्व अभाववांश्च। एवं केवल व्यतिरेक व्याप्तिः वक्तुं शक्यते। एतादृश व्यतिरेक व्याप्ति मात्रं यत्र अस्ति तादृश हेतोः केवल व्यतिरेकी इति नाम साध्याभावस्य हेत्वभावेन व्याप्तिः
भवति। केवलं व्यतिरेकिणम् अन्ये नेच्छन्ति, अद्वैतिनः नेच्छन्ति, विशिष्टाद्वैतिनः नेच्छन्ति। कुतः इति चेत् साध्याभावस्य हेत्वभावेन व्याप्तिर्भवति चेत् प्रकृते हेतोः किम् आयातं? व्याप्तिः यत्रास्ति सः भवति व्याप्यः हेतुः। साध्याभावस्य हेत्वभावेन व्याप्तिश्चेत् इयं व्याप्तिः साध्याभावे अस्ति। तया व्याप्त्या प्रकृत हेतोः किम् आयातम् इति प्रश्नं कुर्वन्ति वेदांत परिभाषायां। परन्तु भाट्टाः केवलं व्यतिरेकिणं स्वीकुर्वन्ति वा न वा इति चेत् तत्र द्विधा गतिः दृश्यते। सामान्यतः न स्वीकुर्वन्ति। अत्र इदम् अवगन्तव्यं, ये केवलं व्यतिरेकिणं स्वीकुर्वन्ति तार्किकाः ते अर्थापत्तिं न स्वीकुर्वन्ति पृथक् प्रमाणत्वेन। ये हि अर्थापत्तिं स्वीकुर्वन्ति ते केवलं व्यतिरेकिणं हेतुं न स्वीकुर्वन्ति। इयं भिदा अस्माभिः ज्ञातव्या। कौमारिलाः अर्थापत्तिं पृथक् प्रमाणत्वेन स्वीकुर्वन्ति। तदेव अत्र लिखितमस्ति, तञ्च कौमारिलाः प्रायः नेच्छन्ति व्यतिरेकिणं तत्स्थाने च अभिषिञ्चन्ति पंचमीं प्रवृत्तिं पुनः। कौमारिलाः केवलं व्यतिरेकिणं प्रायो नेच्छन्ति इति शब्दः उक्तः। कुतः कः क्लेशः एतेषां? केवलं व्यतिरेकी विचारे तत्त्वचिन्तामणौ सम्यक् उपपादितं वर्तते। केवलं व्यतिरेकी स्वीकर्तव्यो वा न वा इति वेदान्तदेशिकैः केवलं व्यतिरेकी च साधनदशामेव नासादयति इत्यारभ्य केवलं व्यतिरेकी खण्डनं कृतं वर्तते। वेदांत परिभाषायाम् अद्वैतिभिः खण्डनं कृतं वर्तते। अत्र ग्रन्थे वदन्ति किं साध्यते? क्वचित् प्रसिद्धं वस्तु अन्यत्र साध्यते। वयं पश्यामः, पर्वते वह्निः साध्यते। अयञ्च वह्निः महानसादौ प्रसिद्धः। क्वचित् प्रसिद्धम् अन्यत्र साध्यते हि अनुमानतः। स्वप्रकाशत्व धर्मो हि सिद्धो नान्यत्र कुत्रचित्। स्वप्रकाशत्वाख्यो धर्मः अन्यत्र कुत्रापि न सिद्धः। स्वप्रकाशत्वं साध्यते चेत् तत्र प्रश्नः, कुत्र सिद्धं स्वप्रकाशत्वं? ज्ञाने साध्यते भवता। तथा सति किं भवति? अप्रसिद्धविशेषणो दोषः, अप्रसिद्धविशेषणः इति कश्चन हेत्वाभासः भवति इति वदन्ति। तार्किकाः वदन्ति अप्रसिद्धविशेषणः अपि भवितुमर्हति हेतुः। नाम यस्मिन् पक्षे विशेषणतया प्रयुज्यमानः साध्यः कुत्रापि प्रसिद्धो न भवति, तथापि हेतुः समीचीनः यदि तर्कः अनुकूलः लभ्येत इति। एते वदन्ति तर्कः अप्रसिद्धमर्थं साधयितुं कथं क्षमः भवति? तर्को हि न अप्रसिद्धार्थं क्वचित् साधयितुं क्षमः। अतः अप्रसिद्धता दोषः। तर्के सत्यपि दुस्त्यजः। तर्कः अस्ति चेदपि अप्रसिद्ध विशेषणत्वरूप दोषः भवत्येव इति। अत्र पृच्छन्ति चित्सुखाचार्याः, कुतः अप्रसिद्ध विशेषणत्वं स्वयं प्रकाशत्व अनुमाने? स्वयं प्रकाशत्वं सामान्यतः सिद्धं,
कथं सिद्धं स्वयं प्रकाशत्वं नाम अनन्याधीन प्रकाशत्वम् इतर प्रकाश्यत्व अभावः इतर ज्ञान विषयत्वाभावः प्रथमतः इतर ज्ञान विषयत्वाभावं साधयामः ज्ञान विषयत्वं क्वचित् अत्यन्तं नास्ति नाम ज्ञान विषयत्वं किंचिन्निष्ठ अत्यंताभाव प्रतियोगी धर्मत्वात् इति अनुमानं तैः उक्तम् पश्यतु घटत्वं पटादिषु नास्ति तद्वत् वेद्यत्वं ज्ञान विषयत्वं कुत्रचित् नास्ति इति साधयामः तेन किं भवति ज्ञान विषयत्वाभावः सामान्यतः सिद्धः सः ज्ञान विषयत्वाभावः एव स्वयं प्रकाशत्वं तच्च स्वयं प्रकाशत्वं ज्ञाने पक्षे साध्यते इति आहुः तत्त्वप्रदीपिकायां चित्सुखाचार्याः सामान्यतः अनुमानेन प्रसिद्धेपि विशेषणे कथं कथय पक्षोऽयम् अप्रसिद्ध विशेषणः सामान्यतः अनुमानेन विशेषणं प्रसिद्धं चेदपि कथं कथय पक्ष अयं पक्षः अप्रसिद्ध विशेषणः इति पृच्छन्ति चित्सुखाचार्याः तत्र एतेषां समाधानं भवति अतएव चिदानन्दः केवल व्यतिरेकिणं नैव साक्षान् निराचक्रे नापि साक्षात् उपाददे तस्मात् सामान्यतः सिद्धिहीनाश्चेत् व्यतिरेकिणः सर्वथा वारणीया इत्येतत् तावत् व्यवस्थितम् चिदानंद पंडितः नीति तत्त्वाविर्भावस्य कर्ता सः एवम् उक्तवान् केवल व्यतिरेकी नास्ति पुनः वदामि चिदानंद पंडितः केवल व्यतिरेकिणं न खण्डितवान् नापि स्वीकृतवान् उभयोपि साक्षात् न कृतवान् तस्य अभिप्रायः कः साध्यं यदि सामान्यतः सिद्धं यदि साध्यं सामान्यतः सिद्धं तर्हि अप्रसिद्ध विशेषणत्व दोषः नास्ति इति तस्य अभिप्रायः सर्वथा साध्यम् असिद्धं चेत् अप्रसिद्ध विशेषणत्व दोषः भवति पक्षे विशेषणभूतस्य साध्यस्य अप्रसिद्धत्वं दोषः इति तस्य अभिप्रायः परन्तु अयं ग्रन्थकारः एवं वदति ज्ञानं स्वप्रकाशं ज्ञानत्वादित्य अनुमानं तु वयं स्वीकर्तुं न शक्नुमः कथम् इति चेत् इह च स्वप्रकाशत्वे नास्ति सामान्यतः अनुमा स्वप्रकाशत्वं सामान्यतः अनुमातुं न शक्यते कश्चन धर्मः पूर्वं भवता किम् उक्तं वेद्यत्वम् इति धर्मः क्वचित् अत्यन्तं नास्ति धर्मत्वात् इत्युक्तं तत् अयुक्तम् इति वदति अत्यन्तं नास्ति इति कथम् अत्यन्तं नास्ति क्वचित् नास्तिता इति वक्तुं शक्यते अत्यन्तं नास्तिता शशविषाणादेरेव भवति इति कृत्वा स्वयं प्रकाशत्व अनुमानं तावत् केवल व्यतिरेकिणा भवितुं नार्हति इति
अस्य ग्रन्थकारस्य आशयः। अत्र एवं स्थिते तार्किकाः एवं वदन्ति, सत्यम् अप्रसिद्धविशेषणत्वं दोष एव। केचन तार्किकाः एवं वदन्ति, प्रथमतः साध्यं विशेषीकृत्य अनुमानं कुर्मः। पृथिवी इतरभिन्ना गन्धवत्वात् इति अनुमानं प्रसिद्धं वर्तते। तत्र प्रथमतः पृथिवी इतरभेदवती इति अनुमानं स्वीक्रियते चेत् पृथिवी इतरत् कुत्र प्रसिद्धम् इति प्रश्नः भवति। एवं मास्तु, पृथिव्याम् इतरभेदः इति इतरभेदविशेष्यक अनुमानं प्रथमतः स्वीक्रियताम्। कः आशयः? कः आशयः इति चेत् कः आशयः इति चेत् इतरभेदः किल अप्रसिद्धः, अप्रसिद्धविशेषणक अनुमानं किल न भवति, अप्रसिद्धविशेष्यक अनुमानं भवितुमर्हति इति। अत्र कश्चन विचारः ग्रन्थकारैः कृतः वर्तते। अहम् एकां युक्तिं वदामि। विशिष्टज्ञानं प्रति विशेषणज्ञानं कारणम्। विशिष्टज्ञानं प्रति विशेष्यज्ञानं तु न कारणम्। कुतः? कुतः इति चेत् विशेषणविशिष्टस्य विशेष्यस्य ज्ञानात् पूर्वं विशेषणस्य ज्ञानम् अपेक्षितं। विशेषणेन साकम् इन्द्रियसन्निकर्षः तावत्पर्यन्तं भवितुं नार्हति। कदाचित् न भवेत्। परन्तु विशेष्य ज्ञानं विशिष्ट ज्ञानं प्रति न कारणं विशेष्य इंद्रिय सन्निकर्षेण अन्यथा सिद्धिर्भवति। इंद्रिय सन्निकर्षः अस्ति किल, तेनैव विशिष्ट ज्ञानं भवति। विशेष्य ज्ञानस्य कारणत्वं न वक्तव्यमिति एका युक्तिः। द्वितीया युक्तिः पश्यन्तु, नैयायिकमतरीत्या ब्रूमः। नैयायिकमते सामान्यलक्षणा प्रत्यासत्तिः स्वीक्रियते। धूमत्वेन निखिलधूमानां ज्ञानं सामान्यलक्षणा प्रत्यासत्या भवति इति ते ऊरीकुर्वन्ति। तत्र धूमत्व विशिष्ट धूमज्ञानं भवति किल। धूमत्वं विशेषणं विशेषण विशिष्टानां सर्वेषां धूमानां ज्ञानं भवति। सर्वेषां धूमानां पूर्वं ज्ञानम् अस्ति वा? एतादृश सामान्यलक्षणा प्रत्यासत्य धूमत्व वेषेण धूमत्व आकारेण सर्वेषां धूमानां ज्ञानात् प्राक् सर्वे धूमाः ज्ञाताः वा? न ज्ञाताः। अतः विशेष्य ज्ञानं न कारणमिति नैयायिक ग्रन्थेषु वर्तते। अस्तु, प्रकृते अप्रसिद्ध विशेषणत्व दोष वारणार्थं ते प्रथमतः पृथिव्याम् इतरभेदः इति अनुमितिः, तदनन्तरं पृथिवी इतरभेदवती इति अनुमितिः इति वदन्ति। अयं विषयः इदानीं सञ्जातः। इतः परं तत्र अन्यः विषयः वर्तते, अवश्यं ज्ञातव्यः विषयः। हेतोः पञ्चरूपाणि अपेक्षितानि। पक्षसत्त्वं, सपक्षसत्त्वं, विपक्ष असत्त्वं, अबाधितत्वं, असत्प्रतिपक्षितत्वम् इति पञ्चरूपाणि अपेक्षितानि। पक्षसत्त्वं, सपक्षसत्त्वं, विपक्षासत्त्वं,
अबाधितत्वम् असत्प्रतिपक्षितत्वम् इति पञ्चरूपाणि अपेक्षितानि। तत्र पर्वतः वह्निमान् धूमादित्यत्र सर्वमस्ति। धूमः पक्षे पर्वते वर्तते, पक्षसत्वम्। सपक्षे महानसादौ धूमः वर्तते। सपक्षो नाम निश्चित साध्यवान्। महानसादिः तत्र धूमः वर्तते। विपक्षः निश्चित साध्याभावान्, वन्यभाववत्वेन निश्चितः। हृदादिः तत्र धूमः नास्ति, विपक्षे असत्वम् अस्ति। अबाधितत्वं पर्वते वन्यभावः नास्ति। असत्प्रतिपक्षितत्वं पर्वते वन्यभाव साधकं हेत्वन्तरं नास्ति इति पञ्चापि रूपाणि पर्वतः वह्निमान् धूमादित्यत्र हेतौ वर्तन्ते। परन्तु केवलान्वयी स्थले विपक्षः एव नास्ति, साध्यशून्यः एव नास्ति इति कृत्वा तत्र विपक्षा सत्वं वक्तुं न शक्यते। केवल व्यतिरेकी स्थले सपक्षः नास्ति, निश्चित साध्यवान् दृष्टान्तः नास्ति इति कृत्वा तत्र सपक्षसत्वं पूर्वं ज्ञातुं न शक्यते इति वदन्ति। अत्र अनुमानं पुनः द्विविधं स्वीकृतं। सामान्यतो दृष्टं दृष्टम् इति उदाहरणम् उच्यते। दृष्टं नाम दृष्टैक व्यक्ति विषयं दृष्टमिष्टं हि मादृशां कृत्तिकोदयमालक्ष्य रोहिण्यनुमितिर्यथा। कृत्तिकोदयेन रोहिण्यनुमानं क्रियते। दृष्टं सामान्यतो दृष्टम् इति भेदः चिदानंद पंडितेन उक्तः वर्तते। तद् द्विविधं दृष्टं सामान्यतो दृष्टञ्च इति। तत्र दृष्टैक विषयं दृष्टं यथा स्वरेण पुत्रानुमानम् इत्युक्तम्। स्वरेण स्वस्य पुत्रः अनुमीयते। तत्र दृष्टम् अनुमानं भवति। कृत्तिकोदयेन रोहिण्याः आसक्तिः अनुमीयते। सामान्यतो दृष्टं नाम सामान्यतः व्याप्ति दृष्ट्या अनुमानं। यथा धूमेन वह्न्यनुमानं। सामान्यतः धूमः यत्र यत्र दृष्टः तत्र वह्निर्दृष्टः इति कृत्वा प्रकृते पर्वते वह्नेः अनुमानं भवति। इदं तावत् सामान्यतो दृष्टम् इति उच्यते। तार्किकास्तु एवं न वदन्ति। प्रत्यक्ष स्थले अनुमानं दृष्टं भवति। प्रत्यक्ष योग्यार्थ विषयकम् अग्नि अनुमानम् अस्ति, तद् दृष्टम् इति उच्यते। सामान्यतो दृष्टं नाम अतीन्द्रियार्थ विषयकं चक्षुराद्यनुमानम् इति वदन्ति ते। तत्र न्यायभाष्ये पूर्ववत् अथ तत्पूर्वकं त्रिविधम् अनुमानं पूर्ववत् शेषवत् सामान्यतो दृष्टञ्च इति प्रसिद्धं सूत्रं वर्तते। तत्सूत्र व्याख्याने वर्णकद्वयम् अस्ति। द्वितीय वर्णके सामान्यतो दृष्टं नाम किमिति पृष्टे तैः वात्स्यायन
वात्स्यायनैः एवं भाषितम् इच्छादिभिः आत्मा अनिमीयते इच्छादिभिः आत्मा अनिमीयते किल तत् सामान्यतो दृष्टम् इत्युक्तम् कथम् इति चेत् इच्छा द्वेष प्रयत्न सुख दुःख ज्ञानानि आत्मनो लिंगम् इति सूत्रं तदेव स्मर्यते अत्र इच्छादिभिः आत्मा अनिमीयते तत्र इच्छादिभिः साक्षात् आत्मा कथम् अनुमातुं शक्यते इति चेत् तत्र भाष्यकाराः वदन्ति इच्छादयो गुणाः गुणाश्च द्रव्य संस्थानाः तद् यदेषां स्थानं स आत्मा पश्यन्तु इच्छादीनां गुणत्वं सर्वैः ज्ञायते इच्छादयः द्रव्याश्रिताः गुणत्वात् इति द्रव्याश्रितत्वम् अनुमीयते तच्च द्रव्यं प्रसिद्धद्रव्येषु नान्तर्भवति इति कृत्वा अतिरिक्तं द्रव्यम् आत्मा सिद्ध्यति इति ते तत्र वदन्ति नाम अतीन्द्रियार्थ विषये सामान्यतो दृष्टम् इति ते वदन्ति इदं तु नैयायिकमतं परन्तु एते न च अतीन्द्रियवस्तूनां प्राग्दृष्टाकारयोगिता दृश्यत्वं तेजसां दृष्टं चक्षुषस्तदसंभवात् अतएव हि सर्वत्राप्यत्यन्तादृष्ट साधने विशेष बाधकं नाम दोषं घोषयिता स्महे एते वदन्ति अतीन्द्रिय अर्थ विषयक अनुमानं तु नास्ति चक्षुः अनुमीयते चक्षुः केनापि न दृष्टं वर्तते अतीन्द्रियं वर्तते इन्द्रियाणि सर्वाण्यपि अतीन्द्रियाणि चक्षुषा अनुमानं क्रियते तद् तत् अतीन्द्रियार्थ विषयकम् अनुमानं सामान्यतो दृष्टम् इति नैयायिकाः वदन्ति एते खण्डयन्ति तत्र विशेषबाधकम् इति दोषः भवति इति वदन्ति विशेषबाधकं नाम किम् इति चेत् तत्र सर्वत्र अदृष्टस्य साधनं यदि क्रियते तत्र विशेषबाधकम् इति कोऽर्थः तत्र दृष्टान्ते येन रूपेण पदार्थाः प्रसिद्धाः भवन्ति तद् विपरीत रूपेण कश्चित् पदार्थः यदि सिषाधैषितः तर्हि विशेषबाधः तत्र या आकृतिः वर्तते यः आकारः दृष्टान्ते गृहीतः तद् आकार विसदृशः आकारः साधयितुं न शक्यते इति अत्यंत विसदृशः आकारः साधयितुं न शक्यते इति आशयः तत्र विशेषबाधक विषये नैयायिकैरपि किञ्चित् उक्तमस्ति एतत् सर्वं विस्तराय भवति इति कृत्वा वयम् एतावता अत्र विरमामः तत्र अवयवाः वक्तव्याः इति मया उक्तं श्वः अवयवाः हेत्वाभासाश्च उच्यन्ते अद्य एतावता अहं विरमामि।